ततो मगधूव्रता चिरनिरोदसं क्लेशितं शताष्टकयुतायुत द्वितयमीश भूमिव्रताम् अनाथशरणायते कमपि पूरुषं प्रायिणोत् अयाचितसमागध क्षपणमेव किम् भूयसा या सुरभिमागधं तदनुनारदोदीरितात् युधिष्ठिरमखोद्यमात् उभयकार्यपर्याकुलः विरुद्धजैनोध्वरात् उभयसिद्धिरित्युद्धवे शशं सुषिनिजै समं अशेषदयितायुते त्वयि समागते धर्मजो विजित्य स जैमहीं भवदपाङ्गसंवर्धितैः श्रियं निरुपमां वहन्न अह भक्तदासायितं मागदे प्रहितवान् सभिमार्जुनम् गिरिव्रजपुरं गताः तदनुदेवयूयं त्रयो यया च समरोत्सवं द्विजमिषेण तं मागधम् अपूर्णसुकृतं त्वमुं पवनजेन सङ्ग्रामयन् निरीक्षसः जिष्णुना त्वमपि राजयुध्वा स्थितः अशान्तसमरोद्धतं विटपपाटनासंज्ञया निपात्यजरसुतं पवनजेन निष्पाटितं विमुच्य नृपतिर्मुदा समनुगृह्य भक्तिं परा दिदेशितगत अपि च धर्मगुप्तैर्भुवः प्रचकृषियुधिष्ठिरे तदनुराजसूयाध्वरं प्रसन्नभृतकीभवत् सकलराजकव्याकुलं त्वमप्ययैजगत्पते द्विजपदावनेजादिकं च कर्त किमु कथ्यते नपवरस्य भाग्योन्नतिः ततः सवनकर्मणि प्रवरमृग्य पूजाविधिं विचार्य स देवनाक अनुगत सधर्मात्मजः व्यधत्त भवते मुदा सदसि विश्वभूतात्मने तदा ससुरमानुषं भुवनमेव तृप्तिं ददौ ततः सभदि चेदिपो मुनिरपेषु तिष्ठ स्वः सभाजयति को जडः पशुपदुर्दुरूटं वटुम् इति त्वयि स दुर्वचो विततिमुद्गमन्नासनात् उदापतदुदायुधः समपतन्नमुं पाण्डवाः निवार्य निजपक्षगान अभिमुखस्य विद्वेषिणः त्वमेव जृषे शिरो दनुजदारिणा स्वारिणा जनुस्त्रितयलब्धया सततचिन्तया शुद्धधीः त्वया स परमेकताम् अदृतयोगिनां दुर्लभाम् ततसुमहितेत्वया, सुमहिते त्वया क्रतुवरे निरूढे जनो ययौ जयति धर्मजो जयति कृष्ण इत्यालपन्न, खलः तु सुयोधनो दुतमनासपत्नश्रिया मयार्पितसभामुखे तलजलभ्रमदा भ्रमीत् तदा हसितमुत्थितं द्रुपदनन्दनाभीमयोः अपाङ्गकलया विभो किमपि धराभरनिराकृतौ सपदि नाम बीजं जनार्दनमरुत्पुरी निलयपायि मामामयात् नारायण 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 श्र